श्रीरंगनाथ मंगलाशासनम्। श्रीनिवास यतीन्द्रादीन् गुरून्नत्वा महात्मनः तत्कृपा परतन्त्रोऽहम् कुर्वे यत्नं हरेस्तुतौ। श्रीरंगे राजते योऽसौ श्रीरंगे यश्च जायते तस्य श्रीरंगनाथस्य स्तवं कुर्वे यथामति। श्रीहस्तलालनानन्दी मृदुपादसरोरुहे सर्वोत्तुङ्गाय नित्यं स्यात् श्रीरङ्गेशाय मङ्गलम्। श्रीनिवास यतीशान गुरुवर्यमवेक्ष्य मे सर्वापराधान् क्षन्त्रे स्यात् श्रीरङ्गेशाय मङ्गलम्। श्रीमत्कौस्तुभरत्नाभा भासुरायासुरारये भूयात् श्रीवत्सवक्षाय श्रीरङ्गेशाय मङ्गलम्। श्रीरङ्गस्थलवास्तव्य भव्यभाग्यफलात्मने आत्मने सर्वतो भूयात् श्रीरङ्गेशाय मङ्गलम्। श्रीमद्वेङ्कटनाथार्य स्तुतिप्रीतहृदे निशम् निशीशाय सदा भूयात् श्रीरङ्गेशाय मङ्गलम्।